गोविन्दं गोकुलानन्दं गोपालं गोपवल्लभं नन्दगोपात्मजं वन्दे श्रीराधा गोलोकविहारिणीं। जय श्री राधे, जय गोमाता। धर्मनराई करुणामय सज्जनवृन्द, धर्मरत्न युट्युब च्यानल र नवरत पराजुली फेसबुक पेजमा यहाँलाई हार्दिक स्वागत छ। आज हामी हरिबोधन एकादशी व्रत कथाको मूल पाठ पारायण लिएर उपस्थित भइसकेका छौँ। त्यसैले आउनुस् हामी मूल पाठ पारायणमै लगाम लगाऊँ। अथ कार्तिक शुक्ल एकादशी व्रत कथा प्रारभ्यते। ब्रह्मोवाच प्रबोधिन्यास महात्म्यं पापग्नं पुण्यवर्धनं मुक्तिप्रदं सुबुद्धीनां शृणुष्व मुनिशक्तमं। तावद्गर्जति विप्रेन्द्र गंगा भागीरथी चितो यावन्नायति पापाग्नि कार्तिके हरिबोधनि तावद्गर्जन्ति तीर्थानि यशमुद्रं सरांसि च यावत् प्रबोधिने विष्णोश्च तिथिर्नायति कार्तिके अश्वमेध सहस्राणि राजसूय शतानि च एकेनैवोपवासेन प्रबोधिन्यं लभिन्नरः। नारद उवाच एकभुक्तेन जन्मोत्थं नक्तेन द्विजनुर्भवं सप्तजन्मभवं पापमुपवासेन नश्यति यद्दुर्लभं पदा प्राप्तं त्रैलोक्ये न तु गोचरं यदप्यप्रार्थितं पुत्र ददाति हरिबोधनि मेरुमन्दरमात्राणि पापान्युग्राणि यानि तु एकेनैवोपवासेन दहते पापहारिणि पूर्वजन्मसहस्रैस्तु यद्दुष्कर्म उपर्जितं जागरेण प्रबोधिन्यं दहते तुलराशिवत् उपवासं प्रबोधिन्यं यः करोति स्वभावतः विधिवन्मुनिशार्दूल यथोक्तं लभते फलं यथोक्तं सुकृतं यस्तु विधिवत् कुरुते नरः स्वल्पं मुनिवर श्रेष्ठ मेरुतुल्यं भवेत् फलं विधिहीनं तु यः कुर्यात् सुकृतं मेरुमात्रकम् अणुमात्रं च चाप्नोति फलं धर्मसेनार्ध संध्याहीने व्रतभ्रष्टे नास्तिके वेदनिन्दके नैतेषां तिष्ठते देहे धर्मशास्त्राविदूषके परादाररते मूर्खे कृतघ्ने बन्धके तथा धर्मो न तिष्ठते देहे एतेषामतिदेहिनां ब्राह्मणो वापि शूद्रो वा सेवते परयोषितं ब्राह्मणीं च विशेषतः चाण्डालसदृशा बुभौ च भर्तृकां वा विधिवां ब्राह्मणीं ब्राह्मणो यदि सेवते मुनिशार्दूल शान्वयो याति संक्षयं परदारभिगमनं कुरुते यो द्विजाधमः सन्ततिर्न भवेत् तस्य फलं जन्मार्जितं नहि गुरुणा स विप्रैश्च योऽहङ्कारेण वर्तते सुकृतं नश्यते शीघ्रं धनं नाप्नोति सन्ततिम् आचारभ्रष्टदेहानां वृषलोगामिनं तथा दुर्जनं सेवमानान् धर्मस्तेषां पराङ्मुखः पतितैः सह सङ्गं च तद्गृहे गमनं तथा ये कुर्वन्ति नृपश्रेष्ठ ते गच्छन्ति यमालये धर्मो नष्टो नृणां येषां स्वागतासनभोजनैः तेषां वै नश्यते वत्स कीर्तिरायुः प्रजासुखं साधूनामपमानं तु ये कुर्वन्ति नराधमा त्रिवर्गफलहीनास्ते दह्यन्ते नरकाग्निना कृतवा वामनं साधूनां ये हृष्यन्ति नराधमा वारयन्ति न ये मूढास्ते पश्यन्ति कुलक्षयम् आचारभ्रष्टदेहस्य पिशुनस्य शठस्य च ददतो जुहतो वापि गतिस्तस्य न विद्यते तस्मान्न त्वचरेत् किञ्चित् दशुभं लोकगर्हितं सदाचारवता भाव्यं यथा धर्मो न नश्यति यो ध्यायन्ते मनोवृत्त्या करिष्यामः प्रबोधिनीं येषां विलीयते पापं पूर्वजन्म सतोद्भवं समतीतं भविष्यं त वर्तमानं कुलायुतं विष्णुलोकं नयत्याशु प्रबोधिनीं तु जागरें वसन्ते पितरोरिष्टा विष्णुलोकेत्यलङ्कृताः विमुक्ता नरकैर्दुःखे पूर्वकर्म समुद्भवैः कृत्वा तु पातकं घोरं ब्रह्महत्यादिकं नरः कृत्वा तु पातकं घोरं ब्रह्महत्यादिकं नरः कृत्वा तु जागरं विष्णुर्धौत पापो भविन्मुनिः दुष्प्राप्यं यत्फलं रम्ये रसमेधादिभिर्मखैः प्राप्यते ततः सुखेनैवं न प्रबोधिन्यं तु जागरे आप्लुत्य सर्वतीर्थेषु दत्वा गाः काञ्चनं महिं न ततः फलमाप्नोति यत् कृत्वा जागरं हरेः जातः स एकः सुकृति कुलं तेनैव पावितं कार्तिके मुनिशार्दूल कृता येन प्रबोधिनी तथा ध्रुवं नृणां मृत्युर्धननाशस्तथा ध्रुवम् इति ज्ञातमुनिश्रेष्ठ कर्तव्यं वैष्णवं दिनं यानि यानि च तीर्थानि त्रैलोक्यं सम्भवन्ति च तानि तस्य गृहे सम्यग् यः करोति प्रबोधिनीं सर्वकृत्यं परित्यज्य तुष्ट्यार्थं चक्रपाणिनः उपैश्यैकादशी रम्यं कार्तिके हरिबोधिनीं सज्ञानी स च योगी च सा तपस्वी जितेन्द्रियः भोगो भोगश्च तस्यास्ति उपास्ते हरिबोधिनीं विष्णुप्रियतरा ह्येषा धर्मसारस्य दायिनी चकृतेनामुपोष एव मुक्तिभाक् च भवेन्नरः प्रबोधिनीमुपोषित्वा न गर्भे विशते नरः सर्वधर्मान् परित्यज्य तस्मात् कुर्वीत नारद कर्मणां मनसा वाचा पापं यत् समुपार्जितं तच्छालयति गोविन्द प्रबोधिन्यं तु जागरे स्नानं दानं जपो होमः समुद्दिश्य जनार्दनं
नरेर्यत् क्रियते वत्स प्रबोधिन्यं तदक्षयम् ईर्चयन्ति न राष्ट्रस्यं भक्त्या देवं च माधवं समुपश्य प्रमुच्यन्ते पापैस्ते शतजन्मभिः महाव्रतमिदं पुत्र महापापो घनाशनं प्रबोधवासरं विष्णुर्विधिवत् समुपोषयेत व्रतेनानेन देवेश परितोष्य जनार्दनं विराजयन् दिशः सर्वा प्रयाति भवनं हरेः कर्तव्येश प्रयत्नेन नरे कान्तिमभिषुभिः एकादशीं ऋषि श्रेष्ठ कार्तिकेतु प्रबोधिनीं बाल्ये यच्चार्जितं वत्स यौवने वार्धके तथा शतजन्मकृतं पापं स्वल्पं वा यदि वा बहु शुष्कं मार्धं मुनिश्रेष्ठ स्वगुह्यमपि नारद तत्क्षालयति गोविन्द मत्स्यमभ्यर्च भक्तितः धनधान्यवः पुण्य सर्वपापहरा परा तामुपोष्य हरिर्भक्त्या दुर्लभं न भवेत् क्वचित् चन्द्रसूर्यपरागे च यत्फलं परिकीर्तितं तत्सहस्रगुणं प्रोक्तं न प्रबोधिन्यं तु जागरात् स्नानं दानं जपो होम बाध्यायोऽभ्यर्चने हरेः तत्सर्वं कोटितुल्यं तु प्रबोधिन्यं तु यत्कृतं जन्म प्रवृत्ति यत्पुण्यं नरेणाभ्यर्जितं भवेत् वृथा भवति तत्सर्वम् अकृत्वा कार्तिकव्रतम् अकृत्वा नियमं विष्णुः कार्तिकं य क्षिपेन्नरः जन्मार्जितस्य पुण्यस्य फलं नाप्नोति नारदः तस्मात् त्वया प्रयत्नेन देवदेवो जनार्दनः उपासनीयो विप्रेन्द्र सर्वकामफलप्रदः परान्नं वर्जयति यस्तु कार्तिके विष्णु तत्परः परान्न वर्जनात् वत्सः चान्द्रायण फलं लभेत न तत्तातुष्यते यज्ञर्न दानेर वा गजादिभिः यथा शास्त्रकथालापे कार्तिके मधुसूदनः ते कुर्वन्ति कथां विष्णुर्ये शृण्वन्ति समाहिताः श्लोकं वा श्लोकपादं वा कार्तिके गोशतं फलं सर्वधर्मान् परित्यज्य ममाग्रे कार्तिके नरेः शास्त्रावधारणं कार्यं श्रोतव्यं च सदा मुनिः श्रेयसा लोभबुद्ध्या वा यः करोति हरेः कथां कार्तिके मुनिशार्दूल कुलानां तारयच्छतं नित्यशास्त्रविनोदेन कार्तिकं यः क्षिपेन्नरः निर्दहेत् सर्वपापानि यज्ञयुतफलं लभेत नियमेन नरो यस्तु शृणुते वैष्णवीं कथां कार्तिके तु विशेषेण गोसहस्रफलं लभेत प्रबोधवासरे विष्णु कुरुते यो हरे कथां सप्तदीपवती दाने तत्फलं लभते मुनिः श्रुत्वा विष्णुकथां दिव्यम् ईर्चयन्ति कथा दिवं स्वशक्त्या मुनिशार्दूल तेषां लोकः सनातनः ब्रह्मणो वचनं श्रुत्वा नारद पुनरब्रवीत नारद उवाच विधानं ब्रूहि मे स्वामिन् नेकादश्या सुरोत्तमः ऋणेन येन भगवान् यादृशं फलमाप्नुयात् नारदस्य वच श्रुत्वा ब्रह्मवचमब्रवीत ब्रह्ममुहूर्ते चोत्थाय एकादश्यां द्विजोत्तमः स्नानं चैव प्रकर्तव्यं दन्तधावनपूर्वकं नद्यां तडागे कूपे वा वाप्यं गेहे तथैव च केशवं चैव सम्पूज्य कथाया श्रवणं तथा नियमार्थे महाभाग इमं मन्त्रमुदीरयेत् एकादशीं निराहार स्नेत्वा हनिः परेह्यहं वक्ष्यामि पुनरेकाक्ष शरणं मे भवाच्युत अमुं मन्त्रसमुच्चार्य देवदेवस्य चक्रिणः भक्तिभावेन तुष्टात्मा उपवासं समर्पयेत् रात्रौ जागरणं कार्यं देवदेवस्य सन्निधौ गीतं नृत्यं च वाद्यं च तथा कृष्णकथां मुनिः यः करोति स पुण्यात्मा त्रैलोक्योपरि संस्थितः बहुपुष्पैर्बहुफले कर्पूरा गरुकुङ्कुमैः हरे पूजा विधातव्यः कार्तिक्यां बुधवासरे विक्तसाठ्यं च कर्तव्यं सम्प्राप्ते हरिवासरे यस्मात् न पुण्यसंख्यातं प्राप्यते मुनिशक्तमः फलेर्नानाविधेरं दिव्यैर्प्रबोधिन्यं तु जागरे शङ्खत्वयं समादाय ह्यर्घ्योदेवो जनार्दने यत्फलं न सर्वतीर्थेषु सर्वदानेषु यत्फलं तत्फलं कोटिगुणितं तत्त्वार्घ्यं बुधवासरे अगस्त्यकुसुमैर्दिभिः पूजयेद् यो जनार्दन देवेन्द्रोऽपि मुनिश्रेष्ठ करोति करसम्पुटं न तत्करोति विप्रेन्द्र तपसा तोषितो हरिः यत्करोति ऋषिकेशो मुनिपुष्पैरलङ्कृतः बिल्वपत्रे च ये कृष्णं कार्तिके कलिवर्धने पूजयन्ति महाभक्त्या मुक्तिस्तेषां मयोदिता तुलसीदलपुष्पैश्च पूजयन्ति जनार्दनं कार्तिके सकलं वत्स पापं जन्मयुतं दयेत दृष्टा स्पृष्ट्वाथवा ध्याता कीर्तिता नमिता स्तुता रोपिता स्वचिता नित्यं पूजिता तुलसी शुभा नवदा तुलसी भक्तिं ये कुर्वन्ति दिने दिने युगकोटिसहस्राणि ये वसन्ति हरेर्गृहे रोपिता तुलसी यवत् कुरुते मूलविस्तरं तावद् युगसहस्राणि तनोति सुकृतं मुने यावत् शाखां न प्रशाखाभिर्बीजपुष्पदलैर्मुने रोपिता तुलसी पुंभिर्वर्धते वसुधातले कुले तेषां तु ये जाता ये भविष्यन्ति ये गता आकल्पयुगसहस्रं तेषां वासो हरिर्गृहे कदम्बकुसुमैर्देवं योर्चयन्ति जनार्दनं तेषां यमालयो दैव प्रसादात् चक्रपाणिनः दृष्टकदम्बकुसुमं प्रीतो भवति केशवः किं पुनः पूजितो विप्र सर्वकामप्रदो हरिः य पुनः पाटला पुष्पैर्वसन्ते गरुडध्वजम् अर्चयेत् परया भक्त्या मुक्तिभागी भवेद्धियः सः।
बकुलाशोक कुसुमेर हेर्चयन्ति जगत्पतिम ईशोकान्ते भविष्यन्ति यावत् चन्द्र दिवाकरौ हेर्चयन्ति जगन्नाथं करवीरैः सीतासितैः चतुर्युगानि विप्रेन्द्र प्रीतो भवति केशवः मञ्जरीं सहकारस्य केशवोपरि ये नरा गच्छन्ति ते महाभागा गोकोटि फलभागिनः दुर्वाङ्कुरा हरिर्यस्तु पूजाकाले प्रेक्षते पूजाफलं शतगुणं सम्यं न गाप्नोति मानवः समीपत्रैस्तु ये देवं पूजयन्ति सुखप्रदं यममार्गो महाघोरो निस्त्रीणस्तेस्तु नारदः वर्षकाले तु देवेशं कुसुमेर्चम्पकोद्भवेः अर्चयन्ति न ते मर्त्य संसारेषु पुनर्भवेः कुम्भीपुष्पं तु विप्रर्षे ये गच्छन्ति जनार्दनं सुवर्णफलमात्रं ते लभन्ते वै फलं मुने सुवर्णकेतकी पुष्पं यो ददाति जनार्दने कोटिजन्मार्जितं पापं दहते गरुडध्वजः कुङ्कुमारुणवर्णां च गन्धाढ्य शतपत्रिकां यो ददाति जगन्नाथे श्वेतदीपालये वसेत एवं सम्पूज्य रात्रौ च केशवं भुक्तिमुक्तिदं प्रातरुत्थाय च ब्रह्मन् गत्वा तु सजलं नदीं तत्र स्नात्वा च पीत्वा च कृत्वा पूर्वाण्यिकीः क्रियाः गृहे गत्वा च सम्पूज्य केशव विधिवन्नरेः व्रतस्य पूरणार्थाय ब्राह्मणाय भोजयेत् सुधीः क्षमापयेत् च शिरसा भक्तियुक्तेन चेतसा गुरुपूजा तथा कार्य भोजनाच्छादनादिभिः दक्षिणा चापि दातव्या तुष्ट्यार्थं च कृपाणिनः भूयसी चैव दातव्या ब्राह्मणेभ्यः प्रयत्नतः नियमश्चैव सन्त्यज्यो ब्राह्मणाग्रे प्रयत्नतः कथयित्वा द्विजेभ्यस्तद् दद्यात् शक्त्या च दक्षिणां नक्तभोजिनरो राजन् ब्राह्मणान् भोजयेत् शुभान् अयाचिते बलिर्वर्धं सहिरण्यं प्रदापयेत् अमां शासिः नरो यस्तु प्रदद्येत् गां सदक्षिणां धात्रीस्नाय नरो दद्यात् दधिमाक्षिकमेव च फलानां नियमे राजन् फलदानं समाचरेत तैलस्थाने घृतं देयं घृतस्थाने पयस्मृतं धान्यानां नियमे राजन् दीयन्ते शालितण्डुला दद्याद्भूषयने शय्यं सतुलां सपरीक्षतां पत्रभोजिनरो राजन् भोजनं घृतसंयुतं मौनं घण्टं तिलश्चैव सहिरण्यं प्रदापयेत दम्पत्योर्भोजनं देयं निःस्नेहं सर्षिषायुतं धारणेन स्वकेशानामादर्शं दापयेत् बुधः उपानौ प्रादतव्यम् उपानात् परिवर्जनात् लवणस्य च सन्त्यागे शङ्कराः प्रदापयेत् नित्यं दीपप्रदेयस्तु विष्णुर्वा विबुधालये सदीपं सघृतं ताम्रं काञ्चनं वा दशायुतं प्रदादीय विष्णुभक्ताय पूर्णव्रतहेतवे एकान्तरूपवासे तु कुम्भा नष्टो प्रदापयेत् सवस्त्रान् काञ्चनोपेत सर्वान् सालङ्कृतात् शुभान् सर्वेषामप्यलाभे तु यथोक्तकरणं विना द्विजवाक्यं स्मृतं राजन् सम्पूर्णव्रतसिद्धिदम् न तद्विसर्जयेत् विप्रांस्ततो भुञ्जित च स्वयं यत्त्वं चतुरो मासान् समाप्तिं तस्य चाचरेत एवं य आचरेत् प्राज्ञा सोऽनन्तफलमाप्नुयात् अवसाने तु राजेन्द्र वासुदेवपुरं व्रजेत यश्च विघ्नं समाप्य एवं चातुर्मास्य व्रतं नृप स भवेत् कृतकृत्यास्तु न पुनर्मासु नो भवेत् एतत्कृतमहिपाल परिपूर्णं व्रतं भवेत् व्रतवैकल्यमासाद्य ह्यन्दः कुष्ठिप्रदायते एतत्ते सर्वमाख्यातं यत्पृष्टोऽहमिह त्वया पठनात् श्रवणादापि भवेत् गोदानजं फलम् इति श्रीस्कन्दपुराणे कार्तिकशुक्लप्रबोधिन्ये एकादशी व्रतमाहात्म्यं सम्पूर्णम्। आज हामीले सम्पूर्ण हरिप्रदनी एकादशी व्रत कथाको मूल पाठलाई श्रवण गर्यौं। अहिलेलाई जय श्री राधे, जय गौ माता।